अथ 23 सर्गः। इति ब्रुवति रामे तु लक्ष्मणो वाक्शिरा इव ध्यात्वा मध्यम् जगामाशु सहसा दैन्यहर्षयोः। तदा तु बद्ध्वा भ्रुकुटीम् भ्रुवोर्मध्ये नरर्षभः निशश्वास महासर्पो बिलस्थ इव रोषितः। तस्य दुष्प्रतिवीक्ष्यम् तद्भ्रुकुटी सहितम् तदा बभौ क्रुद्धस्य सिंहस्य मुखस्य सदृशम् मुखम् अग्रहस्तम् विधुन्वंस्तु हस्ती हस्तमिवात्मनः तिर्यगूर्ध्वम् शरीरे च पातयित्वा शिरोधराम् अग्राक्ष्णावीक्षमाणस्तु तिर्यग्भ्रातरमब्रवीत् अस्थाने सम्भ्रमो यस्य जातो वै सुमहानयम् धर्मदोषप्रसङ्गेन लोकस्यानतिशङ्कया कथम् ह्येतदसम्भ्रान्तस्त्वद्विधो वक्तुमर्हति यथा ह्येवमशौण्डीरम् शौण्डीरः क्षत्रियर्षभः किम् नाम कृपणम् दैवमशक्तमभिशंससि पापयोस्ते कथम् नाम तयोः शङ्का न विद्यते सन्ति धर्मोपधासक्ता धर्मात्मन् किम् न बुध्यसे तयोः सुचरितम् स्वार्थम् शाठ्यात् परिजिहीर्षतोः यदि नैवम् व्यवसितम् स्याद्धि प्रागेव राघव तयोः प्रागेव दत्तश्च स्याद्वरः प्रकृतश्च सः लोकविद्विष्टमारब्धम् त्वदन्यस्याभिषेचनम् नोत्सहे सहितुम् वीर तत्र मे क्षन्तुमर्हसि येनैवमागताद्वैधम् तव बुद्धिर्महामते सोऽपि धर्मो मम द्वेष्यो यत्प्रसङ्गाद्विमुह्यसि कथम् त्वम् कर्मणा शक्तः कैकेयीवशवर्तिनः करिष्यसि पितुर्वाक्यमधर्मिष्ठम् विगर्हितम् यदयम् किल्बिषाद्भेदः कृतोऽप्येवम् न गृह्यते जायते तत्र मे दुःखम् धर्मसङ्गश्च गर्हितः तवायम् धर्मसंयोगो लोकस्यास्य विगर्हितः मनसापि कथम् कामम् कुर्यात् त्वाम् कामवृत्तयोः तयोस्त्वहितयोर्नित्यम् शत्रोः पित्रभिधानयोः यद्यपि प्रतिपत्तिस्ते दैवी चापि तयोर्मतम् तथाप्युपेक्षणीयम् ते न मे तदपि रोचते विक्लवो वीर्यहीनो यः सदैवमनुवर्तते वीराः सम्भावितात्मानो न दैवम् पर्युपासते दैवम् पुरुषकारेण यः समर्थः प्रबाधितुम् न दैवेन विपन्नार्थः पुरुषः सोऽवसीदति द्रक्ष्यन्ति त्वद्य दैवस्य पौरुषम् पुरुषस्य च दैवमानुषयोरद्य व्यक्ता व्यक्तिर्भविष्यति अद्य मे पौरुषहतम् दैवम् द्रक्ष्यन्ति वै जनाः यैर्दैवादाहतम् तेऽद्य दृष्टम् राज्याभिषेचनम् अत्यङ्कुशमिवोद्दामम् गजम् मदजलोद्धतम् प्रधावितमहम् दैवम् पौरुषेण निवर्तये लोकपालाः समस्तास्तेनाद्य रामाभिषेचनम् न च कृत्स्नास्त्रयो लोका विहन्यः किम् पुनः पिता यैर्विवासस्तवारण्ये मिथो राजन् समर्थितः अरण्ये ते विवत्स्यन्ति 14 समास्तथा अहम् तदाशाम् धक्ष्यामि पितुस्तस्याश्च यातवा अभिषेकविघातेन पुत्रराज्याय वर्तते मद्बलेन विरुद्धाय न स्याद्दैवबलम् तथा प्रभविष्यति दुःखाय यथोग्रम् पौरुषम् मम ऊर्ध्वम् वर्षसहस्रान्ते प्रजापाल्यमनन्तरम् आर्यपुत्राः करिष्यन्ति वनवासम् गते त्वयि पूर्वराजर्षिवृत्त्या हि वनवासोऽभिधीयते प्रजा निक्षिप्य पुत्रेषु पुत्रवत्परिपालने स चेद्राजन्यनेकाग्रे राज्यविभ्रमशङ्कया नैवमिच्छसि धर्मात्मन् राज्यम् रामत्वमात्मनि प्रतिजाने च ते वीरमाभूवम् वीरलोकभाक् राज्यम् च तव रक्षेयमहम् वेलेव सागरम् मङ्गलैरभिषिञ्चस्व तत्र त्वम् व्यापृतो भव अहमेको महीपालानलम् वारयितुम् बलात् न शोभार्थारिमौ बाहू न धनुर्भूषणाय मे नासिराबन्धनार्थाय न शरास्तम्भहेतवः अमित्रमथनार्थाय सर्वमेतच्चतुष्टयम्
न चाहम् कामयेत्यर्थम् यस्याच्छत्रुर्मतो मम असिना तीक्ष्णधारेण विद्युच्चलितवर्चसा प्रगृहीतेन वै शत्रुम् वज्रिणम् वा न कल्पये खड्गनिष्पेषनिष्पिष्टैर्गहना दुश्चरा च मे हस्त्यश्वरति हस्तोरुशिरोभिर्भवितामही खड्गधारा हता मेऽद्य दीप्यमाना इवाग्नयः पतिष्यन्ति द्विषो भूमौ मेघा इव सविद्युतः बद्धगोधाङ्गुलित्राणे प्रगृहीतशरासने कथम् पुरुषमानी स्यात् पुरुषाणाम् मयि स्थिते बहुभिश्चैकमत्यस्यन्नेकेन च बहूञ्जनान् विनियोक्ष्याम्यहम् बाणान् नृवाजिगजमर्मसु अद्य मेऽस्त्रप्रभावस्य प्रभावः प्रभविष्यति राज्ञश्चाप्रभुताम् कर्तुम् प्रभुत्वम् च तव प्रभो अद्य चन्दनसारस्य केयूरामोक्षणस्य च वसूनाम् च विमोक्षस्य सुहृदाम् पालनस्य च अनुरूपा विमौ बाहू रामकर्म करिष्यतः अभिषेचन विघ्नस्य कर्तॄणाम् ते निवारणे ब्रवीमिकोऽद्यैव मया वियुज्यताम् तवा सुहृत्प्राणयशः सुहृज्जनैः यथा तवेयम् वसुधावशा भवेत् तथैव माम् शाधितवास्मि किङ्करः विमृज्य बाष्पम् परिसान्त्य चासकत्स लक्ष्मणम् राघववंशवर्धनः उवाच पित्रोर्वचने व्यवस्थितम् निबोध मामेष हि सौम्य सत्पथः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 23 सर्गः।